श्रीसरस्वती स्तोत्रम्। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। नारायण उवाच। वाग्देवतायाः स्तवनं श्रूयतां सर्वकामदं महामुनिर्याज्ञवल्क्यो येन तुष्टावतां पुरा। गुरुशापाश्च स मुनिर्हतविद्यो बभूवः तदा जगाम दुःखार्तो रविस्थानं च पुण्यदम्। सम्प्राप्य तपसा सूर्यं कोणार्के दृष्टिगोचरे तृष्टाव सूर्यशोकेन रुरोद च पुनः पुनः। सूर्यास्तं पाठयामास वेदाङ्गमीश्वरः उवाचस्तु हि वाग्देवीं भक्त्या च स्मृतिहेतवे। तमित्युक्ता दीननाथो अन्तर्धानं जगामसः मुनिः स्नात्वा च दुष्टाव भक्तिनम्रात्मकन्धरः। याज्ञवल्क्य उवाच। कृपां गुरु जगन्मातर्मामेवं हततेजसं गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां। ग्रन्थिनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां। लुप्तां सर्वां दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयते भगवान्योगमायया। ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातनी सर्वविद्याधिदेवी या तस्मै वर्ण्यै नमो नमः। यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाधिदेवी या तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्री देवी या तस्यै वाण्यै नमो नमः। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वरणाधिदेवी या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः। यया विनत्र सांख्याकृत संख्यां कर्तुं न संकृते कालसंख्या स्वरूपाया तस्यै देव्यै नमो नमः। व्याख्या स्वरूपाया देवी व्याख्याधिष्ठात्री देवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणी प्रतिभा कल्पना शक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा
स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकार तत्प्रसादेन तथा सिद्धान्तमुत्तमम्। यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः त्वां शिशेव च दद्यो च शतवर्षं च पुष्करे। तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तथा वेद विभागं च पुराणानि चकारः। यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वं दध्यो च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च ये शिष्याः यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तं सुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। कृपां गुरु जगन्मातर्मामेवं हत तेजसं गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां। ग्रन्थिनिर्मित शक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां। लुप्तां सर्वां दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयते भगवान्योगमायया। ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातने सर्वविद्याधिदेवीया तस्मै वर्ण्यै नमो नमः। यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाधिदेवीया तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्रिदेवीया तस्यै वाण्यै नमो नमः।
हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वर्णाधिदेवी या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः। यया विनत्र सांख्याकृत संख्यां कर्तुं न संकृते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः। व्याख्यास्वरूपाया देवी व्याख्याधिष्ठात्री देवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणी प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकारः तत्प्रसादेन तथा सिद्धान्तमुत्तमम्। यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः त्वां शिशेव च दद्यो च शतवर्षं च पुष्करे। तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तथा वेद विभागं च पुराणानि चकारः। यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वां दध्यो च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च ये शिष्यः यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तं सुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेद् ध्रुवम्।
कृपां गुरु जगन्मातर्मामेवं हत तेजसं गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां ग्रन्थिनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां लुप्तां सर्वां दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयते भगवान्योगमायया ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातने सर्वविद्याधिदेवीया तस्मै वर्ण्यै नमो नमः यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाधिदेवीया तस्यै सरस्वत्यै नमो नमः यया विना जगत्सर्वं मूकमुन्वत्तवत्सदा वागधिष्ठात्रिदेवीया तस्यै वाण्यै नमो नमः हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वर्णाधिदेवीया तस्यै चाक्षरायै नमो नमः विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः यया विनत्र साङ्ख्याकृत संख्यां कर्तुं न संकृते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः व्याख्यास्वरूपाया देवी व्याख्याधिष्ठात्रिदेवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणे प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकारः तत्प्रसादेन तथा सिद्धान्तमुत्तमम् यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम् पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः त्वां शिशेव च दद्यो च सत्वर्षं च पुष्करे तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तथा वेद विभागं च पुराणानि चकारः यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वं दद्यो च पुष्करे तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम् अध्यापिताश्च यै शिष्यः यैरधीतं मुनीश्वरैः
ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तं शुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। कृपां गुरु जगन्मातर्मामेवं हत तेजसं गुरुशापात्मृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां। ग्रन्थिनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां। लुप्तां सर्वां दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयते भगवान्योगमायया। ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातने सर्वविद्याधिदेवीया तस्मै वर्ण्यै नमो नमः। यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाब्धिदेव्या तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्रिदेवीया तस्यै वाण्यै नमो नमः। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वरणाधिदेव्या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः। यया विनत्र साङ्ख्याकृत संख्यां कर्तुं न संकृते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः। व्याख्यास्वरूपाया देवी व्याख्याधिष्ठात्रिदेवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणे प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकारः तत्प्रसादेन तथा सिद्धान्तमुत्तमम्। यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि
सिद्धान्तं कर्तुमक्षमः। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः। सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः। त्वांसि सेव च दद्यो च शतवर्षं च पुष्करे। तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः। तथा वेद विभागं च पुराणानि चकारः। यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं। क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं। दिव्यं वर्षसहस्रं च सत्त्वं दद्यो च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम्। उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च ये शिष्याः यैरधीतं मुनीश्वरैः। ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः। दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः। यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः। प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तम्। सुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे। स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे। स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। कृपां गुरु जगन्मातर्मामेवं हत तेजसं। गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते। प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां। ग्रन्थिनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं। प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां। लुप्तां सर्वां दैववासं नवं कुरु पुनः पुनः। यथां कुरुं जनयते भगवान्योगमायया। ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातनी। सर्वविद्याधिदेवीया तस्मै वर्ण्यै नमो नमः। यया विना जगत्सर्वं सस्वजीवन्मृतं सदा। ज्ञानाधिदेव्या तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा। वागधिष्ठात्री देवीया तस्यै वाण्यै नमो नमः। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा। वर्णाधिदेव्या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च। इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः।
यया विनत्र सांख्याकृत संख्यां कर्तुं न संकृते कालसंख्या स्वरूपाया तस्यै देव्यै नमो नमः। व्याख्या स्वरूपाया देवी व्याख्याधिष्ठात्री देवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणे प्रतिभा कल्पना शक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकारः तत्प्रसादेन तथा सिद्धान्तमुत्तमम्। यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं सूत्रास व्यासः कृष्ण कलोद्भवः त्वां शिशेव च दद्यो च शतवर्षं च पुष्करे। तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तथा वेद विभागं च पुराणानि चकारः। यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वं दध्यो च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च ये शिष्यः यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तं सुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। कृपां गुरु जगन्मातर्मामेवं हत तेजसं गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां।
ग्रन्थिनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां लुप्तां सर्वं दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयते भगवान्योगमायया ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातने सर्वविद्याधिदेवीया तस्मै वर्ण्यै नमो नमः यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाधिदेवीया तस्यै सरस्वत्यै नमो नमः यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्रिदेवीया तस्यै वाण्यै नमो नमः हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वर्णाधिदेवीया तस्यै चाक्षरायै नमो नमः विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः यया विनत्र सांख्याकृत संख्यां कर्तुं न संकृते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः व्याख्यास्वरूपाया देवी व्याख्याधिष्ठात्रिदेवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणे प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकारः तत्प्रसादेन तथा सिद्धान्तमुत्तमम् यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम् पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः त्वां शिशेव च दद्यो च सत्वर्षं च पुष्करे तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तथा वेद विभागं च पुराणानि चकारः यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वां दध्यो च पुष्करे तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम् अध्यापिताश्च यै शिष्यः यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः
यां श्रोतुं किमहं श्रोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तं शुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। कृपां गुरु जगन्मातर्मामेवं हत तेजसं गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां। ग्रन्थिनिर्मित शक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां। लुप्तां सर्वां दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयते भगवान्योगमायया। ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातने सर्वविद्याधिदेवीया तस्मै वर्ण्यै नमो नमः। यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाधिदेवीया तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्रिदेवीया तस्यै वाण्यै नमो नमः। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वर्णाधिदेवीया तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः। यया विनत्र साङ्ख्याकृत संख्यां कर्तुं न संकृते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः। व्याख्यास्वरूपाया देवी व्याख्याधिष्ठात्रिदेवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणे प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकार तत्प्रसादेन तथा सिद्धान्तमुत्तमम्। यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः त्वां शिशेव च दद्यो च
शतवर्षं च पुष्करे। तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः। तथा वेद विभागं च पुराणानि चकारः। यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वं दद्यो च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च ये शिष्यः यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तं सुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। कृपां गुरु जगन्मातर्मामेवं हत तेजसं गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां। ग्रन्थिनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां। लुप्तां सर्वां दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयते भगवान्योगमायया। ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातने सर्वविद्याधिदेवीया तस्मै वर्ण्यै नमो नमः। यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाब्धिदेव्या तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्रिदेवीया तस्यै वाण्यै नमो नमः। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वर्णाधिदेव्या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः। यया विनत्र साङ्ख्याकृत संख्यां कर्तुं न संकृते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः। व्याख्यास्वरूपाया देवी व्याख्याधिष्ठात्रिदेवता ब्रह्मसिद्धान्तरूपाया
तस्यै देव्यै नमो नमः। स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणे प्रतिभा कल्पना शक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः। उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा। स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकारः तत्प्रसादेन तथा सिद्धान्तमुत्तमम्। यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः। सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः। त्वांसि सेव च दद्यो च शतवर्षं च पुष्करे। तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः। तथा वेद विभागं च पुराणानि चकारः। यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वं दद्यो च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम्। उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च ये शिष्याः यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः। यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा तेनादृष्ट्वा पुवाच तं सुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। कृपां गुरु जगन्मातर्मामेवं हत तेजसं गुरुशापास्तमृतिभस्त्रं विद्याहीनं च दुःखितं। ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां। ग्रन्थिनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सस्प्रभायां च विचारक्षमतां शुभां। लुप्तां सर्वां दैववासन् नवं कुरु पुनः पुनः यथां कुरुं जनयति भगवान् योगमायया।
ब्रह्मस्वरूपा परमां ज्योतिरूपा सनातनी सर्वविद्याधिदेवी या तस्मै वर्ण्यै नमो नमः। यया विना जगत्सर्वं सस्वजीवन्मृतं सदा ज्ञानाधिदेवी या तस्यै सरस्वत्यै नमो नमः। यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्री देवी या तस्यै वाण्यै नमो नमः। हिमचन्दनकुन्देन्दु कुमुदाम्भोजसन्निभा वर्णाधिदेवी या तस्यै चाक्षरायै नमो नमः। विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सिद्धिर्भारत्यै ते नमो नमः। यया विनत्र सांख्याकृत संख्यां कर्तुं न संकृते कालसंख्यास्वरूपाया तस्यै देव्यै नमो नमः। व्याख्यास्वरूपाया देवी व्याख्याधिष्ठात्री देवता ब्रह्मसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिर्शक्ति ज्ञानशक्ति बुद्धिशक्ति स्वरूपिणी प्रतिभाकल्पना शक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रपच्छ यत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवान् आत्मां कृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स चतुष्टावतां ब्रह्मा चाज्ञया परमात्मनः चकार तत्प्रसादेन तथा सिद्धान्तमुत्तमम्। यदाप्यनन्तपप्रच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वरः सप्रपा निर्मलं ज्ञानं प्रमादध्वंसकारणम्। पुराणसूत्रं सूत्रास व्यासः कृष्णकलोद्भवः त्वां शिशेव च दद्यो च शतवर्षं च पुष्करे। तथा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तथा वेद विभागं च पुराणानि चकारः। यदा महेन्द्रे पप्रच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चित्य तस्य ज्ञानं दधो विभुः। पप्रच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च सत्त्वं दध्यो च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च ये शिष्यः यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चित्यं प्रवर्तन्ते सुरेश्वरे। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैत्यं दैश्च सुरैश्चापि ब्रह्म विष्णु शिवादिभिः। जडीभूतः सहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तोमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदश्च मुहुर्मुहुः। तदा ज्योतिर्स्वरूपा सा
तेनादृष्ट्वा पुवाच तं शुकवीन्द्रो भवेत्युक्ता वैकुण्ठं च जगामहम्। याज्ञवल्क्य कृतं वाणी स्तोत्रं यः सम्यतः पठे स कवीन्द्रो महावाग्मी बृहस्पति समो भवे। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेद् ध्रुवम्।